दशकं 96 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणामकारात् तारो मन्त्रेषु राज्ञा मनुरसि मुनुषु त्वं भृगोर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां नैव तेयो नागानामस्यनन्त सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बले स्वं क्रतुषु च जपयत् न्योऽसि वीरेषु पार्थ भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवत्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमानं श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैर्सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात् मखमखिलपदार्थेषु नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तेस्त्रितयमिह भवत् प्रापकं तत्र तावद् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगोऽधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च त्रिदरसा भक्तियोगोऽख्यमीक्षाम् ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा आविष्टं मां तु दैवात् भवजलनिधिभो तायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवा तायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयै केवलज्ञानलुब्धाः क्लिश्यन्तोऽतीव सिद्धिं बहुतरजनुषाम् अन्तये वाप्नुवन्ति दूरस्थकर्मयोगोऽपि च परमफले नन्वयं भक्तियोगस्त्वामूलादेव हृद्य स्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यत् तस्य मुक्तिकराग्रे त्वद्ध्यानेऽपिह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोरभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुद्धाभ्याम् निर्भिन्नकर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामा नयि भुवनपथे नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमनास्दोषबुद्ध्या भजस्तान् पुष्णीयां भक्तिमेव त्वयि हृदय गते मंशु नङ्क्ष्यन्ति संगाः
कश्चित् क्लेशार्जितार्ध क्षयविमलमतेर्नुध्यमानो जनौघैः प्रेघे वं प्राह विप्रो न खलु मम जनक कालकर्मग्रहा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारीत् उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलः प्रागुर्वशीं प्रयति विवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं शूद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्ण सुखतरमचरत् तद्वदुद्धूतसङ्घं भक्तो तं संक्रियामां पवनपुरपते हन्त मे रुन्दिरोगान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।